सर्वेभ्यः नमो नमः। प्रिय वैयाकरणाः, भवतां सर्वेषामपि कनिष्ठोपाध्याय व्याकरणकक्षायां हार्दिकं स्वागतमस्ति। अद्य आरभ्य वयं प्रतिदिनं व्याकरणकक्षायां प्रवेशं कुर्मः। सर्वेपि छात्राः व्याकरणं गृहीतवन्तः, मन्ये सर्वेषां हार्दिकी रुचिः स्यात्। अस्ति उत्तमं। यदि रुचिः अस्ति तर्हि यत्र परिश्रमः किञ्चित् करणीयः अस्ति। परिश्रमेण सर्वमपि कार्यं सिद्धं भवति। संस्कृतव्याकरणम् अत्यन्तं सरलम्। प्रियछात्राः, अद्य प्रास्ताविककक्षायां वयं व्याकरणस्य प्रयोजनादिकं पठामः। तत्र पुस्तके प्रारम्भे एव प्रास्ताविकम् अस्ति, तद् भवन्तः पश्यन्तु। संस्कृतं नाम दैवी वाक्, अर्थात संस्कृतनामधेया दैवी वाणी अस्ति, दिव्यवाणी अस्ति। सर्वे वदन्ति एव हिंदी भाषायां देववाणी। संस्कृतं किमस्ति? देववाणी अस्ति। एकम्। इयं वाक् अर्थात संस्कृतवाणी किंचित् भेदम् आपन्ना, किंचित् भेदं प्राप्तवती। संस्कृतभाषायाः भेदद्वयम् अभवत्। व्यावहारिकी वाक् भवति, सैव मानुषी वाक् इति उच्यते स्म। तस्याः प्रथमभेदः अस्ति व्यावहारिकी वाणी। व्यावहारिकी अर्थात मानुषी। व्यावहारिकी वाणी एव मानुषी वाणी इति उच्यते स्म, कथ्यते स्म। प्राचीन काले व्यावहारिकी वाणी मानुषी वाक् कथ्यते स्म। इत्थं हि देववाणी, देवी वाक्, मानुषी वाक् इति नामतो द्विविधरूपेण संस्कृतं प्रयुज्यते स्म। अर्थात संस्कृतभाषायाः प्रयोगः द्विप्रकारेण भवति स्म। देवीवाणी रूपेण, देवी वाग् रूपेण, मानुषी वाग् रूपेण। एतेन संस्कृतस्य द्वौ भेदौ दृश्येते। एतत् कथनेन संस्कृतभाषायाः द्वौ भेदौ। तद्यथा शतपथ ब्राह्मणकाण्डे लिखितमस्ति। सः यदिदं पुरा मानुषीं वाचं व्याहरेत् ततो वैष्णवीं ऋचं वा यजुर्वा जपेत्। अर्थात असौ वर्ण्यमानः पुरुषः, कोऽपि पुरुषः, मनुष्यः, यत् इदं पुरा, यत् एतत् वर्ण्यमानं पुरा नाम पूर्वसमये मानुषीं वाचं व्याहरेत्। मानुषीं वाणीं अर्थात व्यावहारिकसंस्कृतं व्याहरेत्, व्यवहारं कुर्यात्, उच्चारयेत्। ततः तत्पश्चात् तदनन्तरं यदा व्यावहारिकसंस्कृतज्ञानं भवति तदनन्तरं वैष्णवीं ऋचं वा अर्थात वैष्णवी ऋग्वेदवाणीं, ऋग्वेदस्य मंत्राणां नाम अस्ति ऋचा, ऋक्। तो वैष्णवीं ऋचम् अर्थात ऋग्वेद मंत्राणि, यजुर्वा यजुर्वेद मंत्राणि वा जपेत्। सरलभाषायां यदि वदामः तर्हि एतस्याः पङ्क्तेः आशयः अस्ति, सर्वप्रथमं मनुष्यः सरलसंस्कृतभाषायाः ज्ञानं कुर्यात्, तदनन्तरं वैदिकमन्त्राणां जपं कुर्यात्, वैदिकमन्त्राणाम् उच्चारणं वा कुर्यात्। तदेव निर्दिशन्ति महर्षयः पतञ्जलयः। भगवान् पतञ्जलि तदेव यत् पूर्वं शतपथ ब्राह्मणैः उक्तं तदेव निर्देशं करोति। स्वकीये महाभाष्ये शब्दानुशासन चर्चा प्रसंगे, यदा महाभाष्य ग्रंथे शब्दानुशासन विषये चर्चा भवति तदा प्रश्नः कृतः अस्ति, तत्र केषां शब्दानाम् अनुशासनम् इति जिज्ञासायाम् इति प्रश्ने उत्तररूपेण वदति वैदिकानां लौकिकानां च। अर्थात वैदिक शब्दानां, लौकिक शब्दानां च। इत्युक्ते शब्दाः अपि संस्कृतभाषायाः शब्दाः द्विविधाः सन्ति, लौकिकाः, वैदिकाश्च। लौकिकशब्दानां व्यवहारं वयं कुर्मः एव, ये वैदिक मंत्रेषु प्रयुज्यन्ते ते वैदिक शब्दाः सन्ति इति महाभाष्यस्य
पष्पशान्निके लिखितमस्ति। पष्पशान्निकं महाभाष्यस्य प्रथम आह्निकस्य नाम अस्ति। आह्निकं नाम अध्यायः। तदिदं वैदिकं लौकिकं च उभयविधं संस्कृतम्। एवं प्रकारेण वैदिक संस्कृतं लौकिक संस्कृतम् एवं उभयविधम्। उभयविधम् इत्युक्ते द्विप्रकारकं संस्कृतं सर्वत्र प्रसिद्धमस्ति, प्रचलितं च वर्तते। अर्थात समस्त विश्वे संस्कृतं द्विप्रकारकं भवति, लौकिक संस्कृतं वैदिक संस्कृतं च। तत्र वैदिक लौकिक संस्कृते वेदः एव परमं निधानम्। तत्र लौकिक संस्कृत वैदिक लौकिक संस्कृते वेदः एव अर्थात वैदिक संस्कृतमेव परमं निधानमस्ति और प्रधानम् अंगीभूतं च यस्य उपकारणानि। अर्थात वैदिक संस्कृतं प्रधानं मुख्यं च अस्ति, लौकिक संस्कृतं तु केवलं सोपानमात्रमस्ति। सोपानेन अन्तिमं लक्ष्यं तदेव वैदिक मन्त्रज्ञानम्। यस्य उपकारकाणि वेदानाम् उपकारकाणि तदङ्गभूतानि वेदाङ्गभूतानि षडङ्गानि सन्ति। वेदानां षड् अङ्गानि, षड् इत्युक्ते एकं द्वे त्रीणि चत्वारि पञ्च षड्, हिन्दीभाषायां 6 इति वदन्ति। वेदानां 6 अङ्गानि भवन्ति। तानि च शिक्षा, निरुक्तं, व्याकरणं, छन्दः, कल्पः, ज्योतिषम् इति। तदुक्तं यथा। एतानि एव श्लोकेन उच्यन्ते। छन्दः पादौ तु वेदस्य हस्तौ कल्पोऽथ पठ्यते ज्योतिषामयनं चक्षुर्निरुक्तं श्रोत्रमुच्यते शिक्षाघ्राणं तु वेदस्य मुखं व्याकरणं स्मृतं तस्मात् साङ्गमधीत्येव ब्रह्मलोके महीयते। प्रिय छात्राः, अत्र सार्धैक श्लोकः लिखितः अस्ति। वस्तुतः श्लोकद्वयमस्ति। भवतां पुस्तके पाणिनीयशिक्षा अस्ति पृष्ठभागे। पीछे यदि भवन्तः पश्यन्ति न पृष्ठभागे, तदा पाणिनीयशिक्षा अस्ति। पाणिनीयशिक्षायाम् एतौ द्वौ श्लोकौ लिखितौ स्तः। वेदाङ्गवर्णने लिखितौ। तत्र लिखितमस्ति छन्दः पादौ तु वेदस्य। वेदस्य अर्थात वेद पुरुषस्य छन्दशास्त्रं पादौ। पादौ इति हिंदी भाषायां वदन्ति चरणौ, अर्थात हिंदी भाषायां वदामः चेत् पैर इति। वेद पुरुषस्य पादद्वयं चरणद्वयं किं शास्त्रं? छन्दशास्त्रम्। हस्तौ कल्पोऽथ पठ्यते। वेद पुरुषस्य हस्तौ किं शास्त्रमस्ति? कल्पशास्त्रम्। कल्पशास्त्रद्वारा एव हस्तकलानाम् उत्पत्ति भवति। संसारस्य यत्किमपि हस्तकौशलमस्ति तत्सर्वं कल्पशास्त्राधीनमस्ति। गृहनिर्माणादिकं यत्किमपि वास्तुकार्यादिकम् अस्ति तत्सर्वं कल्पशास्त्राधीनम्। ज्योतिषामयनं चक्षुः। वेदपुरुषस्य चक्षुः अस्ति ज्योतिषं। वेदपुरुषः ज्योतिषशास्त्रद्वारा अवलोकनं करोति, पश्यति। श्रोत्रम् अस्ति। श्रोत्रम् इत्युक्ते कर्णौ, हिंदी भाषायां कान। अर्थात वेदपुरुषस्य कर्णौ निरुक्तशास्त्रम्। प्रिय छात्राः, यथा व्याकरणशास्त्रं व्युत्पत्तिशास्त्रमस्ति, शब्दानां व्युत्पत्तिं वदति, तथैव वैदिकशब्दानां व्युत्पत्तिं वदति निरुक्तशास्त्रम्। व्याकरणवत् निरुक्तशास्त्रमपि अस्ति। वैदिकशब्दानां निर्वचनं करोति निरुक्तशास्त्रम्। पुनः शिक्षाघ्राणं तु वेदस्य। वेदपुरुषस्य घ्राणं, घ्राणम् इत्युक्ते नासिका, घोणा, नासा, हिंदी भाषायां नाक इति वदन्ति। वेदपुरुषस्य नासिका किं शास्त्रं? शिक्षाशास्त्रम्। और अन्तिममस्ति षष्ठम अंगम मुखम व्याकरणं स्मृतम्। मुखमस्ति वेदपुरुषस्य व्याकरणशास्त्रम्। एवं वेदपुरुषस्य षडङ्गानि सन्ति। प्रिय छात्राः, अत्र सार्ध एक श्लोकः अर्धभागः पुस्तके अस्ति। एवं श्लोकद्वयं कण्ठस्थीकरणीयमस्ति, यतोहि प्रतियोगितायां पुनः परीक्षायां कुत्रापि एतेभ्यः प्रश्नाः भवन्ति।
अत्र एकः तु प्रश्नः आगतः, संस्कृतं कतिविधं? देवी वाक् अस्ति, दिव्यवाणी अस्ति, कतिविधं करे? द्विविधं, लौकिकं वैदिकं च, द्वयोः वैदिकं प्रधानमस्ति। वैदिकसंस्कृतस्य वेदपुरुषस्य कति अङ्गानि सन्ति? षडङ्गानि सन्ति। छन्दः छन्दः, कल्पः, ज्योतिषं, निरुक्तं, शिक्षा, व्याकरणम्। एषु षडङ्गेष्वपि, एषु षट्संज्ञकेषु अपि प्रधानं मुखं स्थानीयं। प्रश्नः भवति, एतेषु षट्सु किं प्रधानं, किं मुख्यमस्ति, किं महत्त्वपूर्णं, सर्वाधिकमस्ति? तत्र लिखितमस्ति मुखस्थानीयं मुखं व्याकरणमेव। प्रिय बालकाः, यद्यपि सर्वे सर्वं पठन्ति, जानन्ति, सर्वमस्ति, वस्तुतः व्याकरणं कस्याः अपि भाषायाः मुख्यम् अङ्गं भवति। यतोहि व्याकरणद्वारा शब्दानां निर्माणं भवति, शब्दद्वारा वाङ्मयस्य निर्माणं भवति। साहित्ये सर्वं, ज्योतिषं, धर्मशास्त्रं, सर्वं यत्किमपि अस्ति वाङ्मयं, तत्सर्वं व्याकरणबलादेव निर्मितं भवति। अतः यथा येन प्रकारेण सर्वेषु अङ्गेषु शरीरे वयं यदि पश्यामः, तो मुखस्य एव प्राधान्यं भवति। यतोहि मुखाङ्गद्वारा एव सर्वेषाम् अङ्गानां विकासः भवति। मुखेनैव वयं भोज्यं पेयं वा स्वीकुर्मः, तेनैव सर्वेषामपि अङ्गानां विकासः सम्भवति। तथैव वेदाङ्गेषु अपि व्याकरणशास्त्रस्य एव प्रामुख्यम् अस्ति। तद्यथोक्तं भर्तृहरिणा। भर्तृहरि महाभाष्ये वाक्यपदीये ग्रन्थे लिखति, इदमाद्यं पदस्थानं सिद्धिसोपानपर्वणां। सिद्धिसोपान सफलतायाः यत् सोपानमस्ति, तेषाम् एतत् प्रथमं स्थानमस्ति। व्याकरणज्ञानं यदि अस्ति, वयं कामपि सिद्धिं प्राप्तुं शक्नुमः। किं च वेदानां वेदः इति व्याकरणम् उपक्रम्य छन्दोगश्रुतिः अन्येष्वपि एतत् परा एव इति नागेशभट्टः अपि, अर्थात एकः नव्यवैयाकरणे अस्ति नागेशभट्टः, सः अपि वदति कि व्याकरणं वेदानां वेदः अस्ति, वेदानामपि वेदः व्याकरणशास्त्रमस्ति इति नागेशभट्टः। अतः इदं व्याकरणम्। इदानीं प्रियछात्राः, षडङ्गानां वर्णनात् परम् अस्य शब्दस्य व्याकरणम् इति शब्दस्य व्युत्पत्तिं वदति। व्युत्पत्तिं वयं पठामः। प्रश्नः आगच्छति, व्याकरणशब्दस्य निष्पत्तिः कथं भवति, किं नाम व्याकरणम्? अतः इदं व्याकरणं व्याक्रियन्ते अर्थात व्युत्पाद्यन्ते, विशेषेण उत्पाद्यन्ते, विशेषेण निर्मीयन्ते शब्दाः अनेन, अर्थात व्याकरणद्वारा शब्दाः व्युत्पाद्यन्ते, व्याक्रियन्ते, अर्थात व्याकरणेन शब्दाः निर्मीयन्ते, येन निर्मीयन्ते तदेव व्याकरणम् इति व्युत्पत्त्या प्रकृति प्रत्यय विभाग द्वारा शब्दानां निर्वचनकरं शास्त्रम्, अर्थात शब्दानां उत्पत्तिकरं शास्त्रम्। शब्द निर्वचन द्वारा शब्द साधुत्व बोधकत्वात् शब्दानुशासनं शास्त्रम् इत्यपि कथ्यते। शब्दानां निर्वचन द्वारा अर्थात व्युत्पत्ति द्वारा शब्द साधुत्व बोधकम्। व्याकरणस्य एका परिभाषा अस्ति, शब्द साधुत्व बोधकम्, अर्थात के शब्दाः साधवः सन्ति, शुद्धाः सन्ति, के शब्दाः अशुद्धाः इति बोधकं यत् शास्त्रमस्ति तदपि व्याकरणम्। और शब्दानुशासनम् अस्य नाम अस्ति शब्दानुशासनं शास्त्रम्, अर्थात शब्दानाम् अनुशासनकर्ता यत् शास्त्रम् अस्ति तस्य नाम व्याकरणम् इति अस्ति। अतः एव व्याकरणं पदशास्त्रम् इति सर्वत्र व्यवह्रियते। अस्मादेव कारणात् व्याकरणं पदशास्त्रम् अपि उच्यते। तो व्याकरणस्य नामानि कानि कानि सन्ति? शब्दसाधुत्वबोधकं शास्त्रं व्याकरणं, शब्दानुशासनं व्याकरणं, पदशास्त्रमपि व्याकरणम्। एते पर्यायाः सन्ति परस्परम्। प्रकृति प्रत्ययार्थ निर्वचन पूर्वक शब्द साधुत्व बोधकत्वेन
लोकतः अर्थ प्रयुक्ते शब्द प्रयोगे शास्त्रेण धर्मनियमः इति भाष्यकारोक्त दिशा धर्म प्रयोजकत्वं मोक्ष साधकं चापि वर्तते। अर्थात व्याकरण शास्त्रम मोक्ष साधकम अपि अस्ति। प्रकृति प्रत्ययस्य अर्थ द्वारा यत् निर्वचनं क्रियते तो तस्य निर्वचन पूर्वक शब्द साधुत्व बोधकेन शब्दानां शुद्धता बोधक कारणेन लोकतः संसारे अर्थ प्रयुक्ते संसारे तस्य अर्थ प्रयुक्ति भवति, अर्थस्य प्रयोगः भवति। तो अर्थ प्रयुक्ते सति शब्द प्रयोगे यदा शब्दस्य प्रयोगः क्रियते तो शास्त्र मध्ये शास्त्र द्वारा धर्म नियमः क्रियते। अर्थात व्याकरण शास्त्रम धर्म प्रयोजकम अस्ति, अतः मोक्षस्य साधकम अपि अस्ति, मोक्षमपि साधयति व्याकरणं। तद यथोक्तम भर्तृहरिणा, भर्तृहरि द्वारा उक्तम अस्ति। तस्माद्यः शब्द संस्कारः सा सिद्धिः परमात्मनः तस्य प्रवृत्ति तत्त्वज्ञस्तद् ब्रह्मामृतमश्नुते। तस्मात् अतः यह शब्द संस्कार अस्ति, यह तस्मात् यह चतुर्थ संधि अस्ति अत्र, अस्मात् कारणात् यह शब्द संस्कार अस्ति, यह शब्दानां संस्कार अस्ति, सा सिद्धिः परमात्मनः, सः परमेश्वरस्य सिद्धिः अस्ति, परमेश्वरस्य प्राप्तिः अस्ति, मोक्षः अस्ति। तस्य प्रवृत्ति तत्त्वज्ञः, तस्य प्रवृत्ति तत्त्वं यह जानाति, तत्त्वं जानाति इति तत्त्वज्ञः, सुधाम जानाति सुधाज्ञ है, सर्वम जानाति इति सर्वज्ञ है, बहु उपसमासे अस्ति अत्र। तो तस्य प्रवृत्तिं तत्त्वं यह जानाति, प्रवृत्ति तत्त्वज्ञ है, तत् ब्रह्मामृतम अश्नुते, तदेव ब्रह्मरूपी अमृतं प्राप्नोति, ज्ञानरूपी अमृतं प्राप्नोति, ब्रह्मणां ज्ञानम्। इत्थं व्याकरणेन शब्द व्युत्पत्ति प्रक्रिया ज्ञानेन विवेक ज्ञानं प्राप्य यह साधु शब्दस्य प्रयोगं करोति तत् जन्य पुण्येन वक्तुः अंतःकरणं शुद्धं भवति। अर्थात एवं प्रकारेण, इत्थम् इत्युक्ते एवं प्रकारेण व्याकरण द्वारा, व्याकरणेन इत्युक्ते व्याकरण द्वारा शब्द व्युत्पत्ति प्रक्रिया ज्ञानेन विवेक ज्ञानं प्राप्य, विवेकना किं करणीयं किं न करणीयम् इति ज्ञानं प्राप्य यह मनुष्य है साधु शब्दस्य प्रयोगं करोति, शुद्ध शब्दानां प्रयोगं करोति, व्यवहारं करोति, तज्जन्य पुण्येन, तत् शुद्ध शब्द द्वारा जन्य नाम उत्पन्न पुण्य द्वारा पवित्र कर्मणा पुण्य कर्मणा वक्तुः, यह वक्ता अस्ति, शुद्ध शब्द वक्ता, साधु शब्दान यह वदति सह साधु वक्ता, तस्य वक्तुः अंतःकरणं शुद्धं भवति, यह शुद्धं वदति तस्य अंतःकरणमपि शुद्धं भवति। तेन शुद्ध अंतःकरण द्वारा यथार्थ ज्ञानेन वास्तविक ज्ञान प्रापणेन ज्ञाने प्राप्ति द्वारा ब्रह्म स्वरूपं जानाति। सत्यं ब्रह्म जगन मिथ्या, ब्रह्म किम् अस्ति, ब्रह्मणे स्वरूपं जानाति, ईश्वरस्य स्वरूपं जानाति। तस्मात् व्याकरणं मोक्ष प्राप्तेः साधनम् इति। अस्तु, इदानीं वयं व्याकरणस्य अध्ययनस्य प्रयोजनम् इति पठामः। एतत् प्रास्ताविकमासीत्। व्याकरणाध्ययनस्य पञ्चमुख्यप्रयोजनानि सन्ति, कथितानि सन्ति महाभाष्यकारेण। महाभाष्ये अर्थात महाभाष्य नामक व्याकरणस्य ग्रन्थे भगवता पतञ्जलिना व्याकरणशास्त्र अध्ययनस्य पञ्चप्रयोजनानि कथितानि सन्ति। प्रथमं प्रयोजनं कथितं तत्र रक्षोहागम लघ्वसन्देहाः प्रयोजनम्, रक्षोहागम लघ्वसन्देहाः प्रयोजनम् इति। अर्थात रक्षा, ऊह, आगमः, लघु, असन्देहश्च इत्येतानि पञ्च मुख्य प्रयोजनानि सन्ति। रक्षा अर्थात वेदानां रक्षा, रक्षार्थं वेदानाम् अध्ययनं व्याकरणं। जनाः प्रश्नं कुर्वन्ति, अरे किमर्थं व्याकरणं पठनीयं? तो प्रथमं प्रयोजनम् अस्ति महाभाष्यानुसारं यत् वेदानां रक्षार्थं
व्याकरणम अध्येयम। अध्येयम इत्युक्ते पठनीयम। वेदानां रक्षां कर्तुम, वेद रक्षार्थम, वेदों की रक्षा के लिए व्याकरणम अध्येयम, व्याकरणम पठनीयम। मंत्र प्रयोग काले वर्णागम विकारादि ज्ञान पूर्वकेन उच्चारणेन मंत्रो यथार्थम अभिष्टम च फलम प्रयच्छति। एवं मंत्र प्रयोगेण वेदानां रक्षा भवति। अर्थात यदा मंत्राणां प्रयोगे भवति, प्रयोग काले अर्थात उच्चारण काले, यदा अनुष्ठानादिकं कुर्वन्ति संसारे जनाः, विभिन्न अनुष्ठानेषु वेदमन्त्राणाम् उच्चारणं भवति, तदा वर्ण आगम विकार आदि ज्ञानपूर्वक यदि उच्चारणं कश्चित् करोति, कश्चित् पंडितः कश्चित् विद्वान् यदि शुद्धम् उच्चारणं करोति, तर्हि सः मंत्र यथार्थम् अभीष्टं फलं प्रयच्छति, वास्तविकं फलं ददाति। एवं यदि शुद्ध प्रयोग द्वारा वेदानां रक्षा भवति। व्याकरण ज्ञानं विना, यदि व्याकरणस्य ज्ञानं नास्ति, कस्यापि मनुष्यस्य व्याकरण ज्ञानं यदि न भवति, तर्हि वर्ण विकारादि ज्ञानं न संभवति, न संभवी, अर्थात संभवं नास्ति। कः वर्णः, अत्र के आदेशः भवति, वर्णपरिवर्तनं कथं भवति, लोपः कथं भवति इति ज्ञानं संभवं नास्ति। तस्मात् कारणात् अतः वर्ण विकारादि ज्ञान द्वारा वेदानां रक्षार्थं व्याकरणस्य अध्ययनम् आवश्यकम्। द्वितीयं प्रयोजनमस्ति ऊह, अर्थात् तर्कः। तर्कज्ञानमपि व्याकरणद्वारा एव आगच्छति। यदि व्याकरणस्य ज्ञानं नास्ति तो कः शब्दः शुद्धः कः अशुद्धः इति तर्कं कर्तुं न शक्यते। वैदिक मंत्राणां प्रयोगकाले यथा अभिष्टं विभक्ति आदि परिवर्तनं व्याकरणं विना न संभवी, अर्थात संभवं नास्ति। तस्मादपि व्याकरणस्य अध्ययनम् आवश्यकमस्ति, अर्थात तर्कज्ञानायापि व्याकरणं पठनीयम्। तृतीयं प्रयोजनमस्ति आगमः। व्याकरणम् आगमः इत्युक्ते शब्दः। व्याकरणम् आगम ग्रन्थे अस्ति। आगम ग्रन्थस्य अध्ययनं निष्कारणमपि कर्तव्यमेव, अर्थात शब्दानां ज्ञानं कारणं विनापि कर्तव्यम्। यदि शुद्ध शब्दानाम् उच्चारणम् अस्ति, उच्चारणज्ञानम् अस्ति, तर्हि मनुष्यः आपणिकः भवतु, व्यापारी वा भवतु, कृषकः वा भवतु, किमपि संसारे कार्यं कुर्यात्, श्रमिक कार्यं वा करोतु, किमपि कुर्यात्, सर्वत्र सफलतां प्राप्नोति। मनुष्य भवन्तः पश्यन्ति एव बालकाः, यत् एकः मनुष्य उत्तमान् शब्दान् प्रयोजयति, सः सर्वेषां प्रियः भवति, और यह एकः मनुष्य अशुद्ध अपशब्दानां प्रयोगं करोति, दुर्वचनानां प्रयोगं करोति, तर्हि सर्वेषां सः अपकीर्ति भाजनः भवति, अपकीर्ति पात्रः भवति। अतः यदि कारणं नास्ति तदापि सर्वैः व्याकरणं पठनीयं। यतोहि व्याकरणद्वारा शब्दानां ज्ञानं भवति, शब्दानां साधुत्वज्ञानं भवति, शब्दानाम् उच्चारणज्ञानं भवति, कथं करणीयम्। और शब्दाः एव संसारे सर्वं कार्यं कारयन्ति। एकः शब्दः सम्यक् प्रयुज्यते तर्हि प्रेम प्राप्नोति, स्नेहं प्राप्नोति, और एकः शब्दः असम्यक्तया प्रयुज्यते तर्हि कदाचित् कपाले चपेटामपि प्राप्तुं शक्नोति। अपशब्दं वदति चेत् चपेटापि कपाले आगच्छति। अतः शब्दज्ञानाय व्याकरणशास्त्रं पठनीयमेव। चतुर्थं प्रयोजनमस्ति लघु। अनन्ताः वै शब्दाः व्यवहारे प्रयुक्ताः, अर्थात संसारे व्यवहारिक संस्कृते विभिन्नभाषासु अनन्तशब्दाः प्रयुक्ताः सन्ति। अर्बुदद्वयमस्ति, प्रायशः 2 अरब संख्यायां। तेषां प्रतिपदोच्चारणपूर्वकं ज्ञानम् असम्भवं, सत्यम्। अनन्तशब्दाः सन्ति, सर्वेषां ज्ञानम् असम्भवं। तस्मात् लघुना उपायेन, लघु उपायद्वारा शब्दज्ञानाय, शब्दानां ज्ञानं कथं भवेत्, व्याकरणज्ञानम् आवश्यकमस्ति। यतोहि व्याकरणम् अतिरिच्य, व्याकरणं विहाय, व्याकरण को छोड़कर कश्चन अतिरिक्तः लघु उपायः न वर्तते, अन्यः उपायः नास्ति। येन उत्सर्गापवाद न्यायेन, सामान्य विशेष न्याय द्वारा लघुनापायेन, लघुनोपायेन, अर्थात लघुना उपायेन, गुणसन्धिः अस्ति अत्र, शब्दज्ञानं प्रयोजनं स्यात्।
तस्मात् लघुवर्थं चाध्येयं व्याकरणम्। अहं वदामि कथं लघुवर्थं। प्रियछात्राः, इको यणचि एकम् सूत्रमस्ति, लघुसूत्रमस्ति। तत्र शब्दत्रयम् इकः यण अचि। एषु त्रिषु अपि लघुशब्देषु कोटिशः यणसन्धेः उदाहरणानि सिद्धानि भवन्ति। केवलमस्ति इकः यण अचि। इ लघुसूत्रमध्ये समस्त यणसन्धिः आगता अस्ति, यणसन्धिः आगतः। एवमेव लघु लघु सूत्रद्वारा 400 व्याकरणशास्त्रे आहत्य मिलित्वा सम्पूर्णव्याकरणशास्त्रे 400 व्याकरणसूत्राणि सन्ति। 4,000 व्याकरण। यदि 400 सूत्राणां ज्ञानं क्रियते, कश्चन करोति, तर्हि सः विश्वस्मिन् विश्वे विद्वान् भवति, विद्वान् भवितुं शक्नोति। तो लघु उपायः व्याकरणमेव अस्ति। इको यणचि कथनेन अनेकानि बहूनि यणसन्धेः उदाहरणानि सिद्धानि भवन्ति, येषां प्रयोगः विभिन्नशास्त्रेषु वाङ्मयादिकेषु क्रियते। अतः लघु उपायद्वारा। पुनः किमस्ति, अहं द्वितीयम् उदाहरणं वदामि। अब पाठ्यक्रमे भवतां रामशब्दः इति आगमिष्यति, तो भवन्तः रामशब्दस्य सिद्धिं तु करिष्यन्ति। यत्र रामः, रामौ, रामः इति पठिष्यन्ति, करिष्यन्ति। किन्तु यदि तस्य सूर्यशब्दः अस्ति, सूर्य, अब सूर्यः, सूर्यौ, सूर्याः अत्र पुस्तके नास्ति। किन्तु यदि शब्दस्य, रामशब्दस्य ज्ञानं यदि क्रियते, तर्हि अकारान्त सर्वेषामपि शब्दानां ज्ञानं सम्भवम् अस्ति। न केवलं सूर्य, अपि तु अकारान्त प्रायशः 50% शब्दाः सन्ति, येषां ज्ञानं रामशब्दस्य प्रक्रियाज्ञानेन सम्भवम् अस्ति। भवन्तः अपि शनैः शनैः तेषां शब्दानां केवलम् एक रामशब्दसिद्धिद्वारा सर्वेषां शब्दानां सिद्धिं भवन्तः कर्तुं शक्नुवन्ति। तो अस्ति न लघुपायः। तो रामः इति कथनेन सूर्यः, विद्यालयः, वृक्षः, चन्द्रः, अध्यापकः, चिकित्सकः, ग्रामः एवं अनेके अकारान्तशब्दाः सिद्धाः भवन्ति। अतः लघु अस्ति। लघु उपायः केवलं व्याकरणमेव अस्ति। अतः लघ्वर्थं व्याकरणं पठनीयम्। पञ्चमं प्रयोजनम् अस्ति प्रियबालकाः, असन्देहः, अर्थात् सन्देहस्य अभावः, सन्देहस्य निवारणं। सन्देहनिवारणाय पादे पादे क्रमे क्रमे अस्माभिः सन्देहः क्रियते। जनाः सन्देहं कुर्वन्ति, एषः शब्दः कथमस्ति, अत्र लघुमात्रा अथवा दीर्घमात्रा कथम् उच्चार्यते। एवं विभिन्नप्रकारेण संशयः क्रियते, संशयः, शङ्का क्रियते। तो स्वरसन्धि समासादिद्वारा अर्थपरिवर्तनं भवति। स्वरकारणात्, कदाचित् सन्धिकारणात्, कदाचित् समासादिद्वारा अर्थस्य परिवर्तनं भवति। तत्र शब्दविषयके सन्देहे जाते यदा शब्दसम्बन्धी सन्देहः भवति, तद् निराकरणाय, तस्य सन्देहस्य निराकरणं व्याकरणं विना न कर्तुं शक्यं, व्याकरणशास्त्रं विना कर्तुं न शक्यते। अतः असन्देहार्थमपि व्याकरणाध्ययनं कर्तव्यम्। अस्तु, अद्य वयम् एतदेव पठामः। अग्रिमं कालांशं स्वीकृत्य पुनः अहम् उपस्थितः भविष्यामि। तावत् भवद्भ्यः सर्वेभ्यः नमो नमः। प्रियछात्राः, मम वारं कथनमस्ति यत् व्याकरणं सरलं। कदाचित् किं भवति, भवतां प्रवेशः स्यात्। केचन सामान्यशिक्षातः अपि सामान्यसंस्कृतं पठित्वा बालकाः अत्र आगताः सन्ति। भवत्सु केचन नूतनाः बालकाः अपि सन्ति। तेषां मनसि भयं न भवेत्। प्रारम्भे किञ्चित् भयं लगति, किन्तु शनैः शनैः भयं दूरं गमिष्यति। प्रियछात्राः, व्याकरणं यदि भवन्तः पठिष्यन्ति, तर्हि सर्वेषु शास्त्रेषु भवतां गतिः भविष्यति। अहम् एतदेव निवेदनं करोमि यत् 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 अहं प्रतिदिनं किमपि लघु लघु पाठयामि। अद्य किं पाठितम्? अद्य केवलं व्याकरणाध्ययनस्य प्रयोजनं पाठितमस्ति। वेदानां षडङ्गानि सन्ति, तत् पाठितम्, और संस्कृतस्य भेदद्वयमस्ति, एतत् पाठितमस्ति। तो एतद् यत् किमपि अद्य पठितमस्ति, तद् भवन्तः
स्वकीय उत्तरपुस्तिकायां दृष्ट्वा पंजिका अस्ति, रजिस्टर् निर्माणं कर्तव्यं, पंजिका निर्माणं कर्तव्यं, पंजिकायाम् एवं लघु लघु प्रश्ननिर्माणं कृत्वा एतत् सर्वं लिखन्तु। यथा संस्कृतं कतिविधम्, उत्तरं द्विविधं, लौकिकं वैदिकं च, वेदांगानि कति, वेदस्य कति अंगानि, उत्तरं षडंगानि, वेदांगानि कानि सन्ति, कौन कौन से हैं, तो तत्र उत्तरम् अस्ति शिक्षा कल्प व्याकरणं निरुक्तं छन्द ज्योतिषं। व्याकरणाध्ययनस्य कति प्रयोजनानि, मुख्य प्रयोजनानि कति सन्ति, पंच सन्ति, कानि कानि सन्ति, रक्षा, ऊह, आगमः, लघु असन्देह। एवं लघु लघु प्रश्न निर्माणं कर्तव्यं स्वकीय पंजिकायां रजिस्टर् मध्ये। अस्तु, वयं पुनः अग्रिमं विषयं स्वीकृत्य अग्रिम व्याकरणशास्त्रस्य प्रवक्ता आचार्यः इति विषयं स्वीकृत्य वयं पुनः अग्रिम कालांशे मिलामः। तावत् भवद्भ्यः सर्वेभ्यः नमो नमः।